श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। प्रथमाध्यायस्य चतुर्थे पादे नवमं प्रोक्षण्यधिकरणम्। पूर्वस्मिन् अधिकरणे बर्हिरादि शब्दानां जातिवाचित्वं साधितम्। अधुना अस्मिन् अधिकरणे प्रोक्षण्यादीनां यौगिकानां शब्दानां जातिवाचित्वं नास्ति इति निरूप्यते। तस्मात् पूर्वाधिकरणेन अस्य अधिकरणस्य आपवादिकी संगतिः अस्ति। अस्मिन् अधिकरणे श्लोकद्वयं पठ्यते। प्रोक्षणी संस्कृतिर्जातिः योगो वा सर्वभूमिषु तथोक्ते संस्कृतिर्जातिः स्याद्रूढेः प्रबलत्वतः अन्योन्याश्रयतो नाद्यः न जातिः कल्प्यशक्तितः योगस्यात् क्लिप्तिशक्तित्वात् क्लिप्तिर्व्याकरणात् भवेत् इति। अस्य अर्थः दर्शपूर्णमासयोः श्रूयते किं प्रोक्षणीरासादय इति वाक्यं श्रूयते। अत्र अस्मिन् वाक्ये आसादनं विधीयते। कस्य आसादनम् इत्युक्ते प्रोक्षणार्थम् अपेक्षितायाः प्रोक्षण्याः। तत्रैव विचारः प्रोक्षणी शब्दार्थः कः इति विचारः क्रियते। प्रोक्षणीः आसादय इति विषयवाक्यं वर्तते। तत्र प्रोक्षणी शब्दस्य अभिमन्त्रण आसादनादि संस्कृतिः प्रवृत्ति निमित्तम्। अस्मिन् वाक्ये प्रोक्षणी शब्दः यः अस्ति तस्य अर्थः कः इति विचारे क्रियमाणे अभिमन्त्रणम् एवं आसादनम् एतादृश संस्कार विशिष्टः पदार्थः प्रोक्षणी शब्दार्थः। अभिमन्त्रणं नाम मन्त्रेण इत्युक्ते मन्त्रम् उच्चरन् एवं दर्शनं। लोके तथा अभिमन्त्रणं क्रियते। यथा सन्ध्यावन्दनादिषु सूर्यश्च मामन्युश्च इत्यादि मन्त्रपठनावसरे अस्माभिः मन्त्रोच्चारणपूर्वक दर्शनं क्रियते हस्ते विद्यमानस्य जलस्य। तदेव अभिमन्त्रणम् इति उच्यते। तादृश संस्कारः एवं आसादनं निर्दिष्टस्थाने स्थापनम् एवं रूपेण संस्कार विशिष्टः पदार्थः अधुना प्रोक्षणी शब्दस्य अर्थः इति अवगम्यते। अस्माभिः कश्चन न्यायः पूर्वं पठितः वर्तते। मीमांसा शास्त्रानुरोधेन विशेषणे शक्तिः इति। अतः तन्न्यायानुसारेण अत्रापि संस्कार विशिष्टः पदार्थः लोके अर्थः चेत् एतच्छास्त्रानुरोधेन विशेषणे शक्तिः इत्यङ्गीकृतं चेत् अधुना संस्कारे संस्कारः तादृश शब्दार्थः भवति। अर्थात् तत्र विद्यमान आसादनं वा एवं रूपेण यः संस्कारः तत्र विहितः सः अर्थः भवति इति कथयति पूर्वपक्षी। पश्यन्तु, तत्र प्रोक्षणी शब्दस्य अभिमन्त्रण आसादनादि संस्कृतिः संस्कारः संस्कृतिः इति द्वयोः शब्दयोः अर्थः समानः। अतः तादृश संस्कृतिः संस्कारः एव प्रवृत्तिनिमित्तम्। कुतः? सर्वेषु वैदिक प्रयोग प्रदेशेषु
संस्कृतानामेव अपां प्रोक्षणीयशब्देन उच्यमानत्वात् इत्येकः पक्षः। प्रथमः पूर्वपक्षः। कुतः संस्कारः एव अर्थः इत्युच्यते इति चेत् प्रोक्षण्यादिशब्दानाम् उपयोगः लोके तथा अधिकतया न दृश्यते, किन्तु कुत्र दृश्यते इत्युक्ते वैदिकप्रयोगेष्वेव। तत्र तु प्रयोगे एतादृश संस्कार विशिष्ट अपामेव एतादृश शब्देन व्यवहारः क्रियते, प्रोक्षण्यादि शब्देन व्यवहारः क्रियते। तस्मात् संस्कृतिः संस्कारः स एव अर्थः इति उच्यते। सर्वेषु वैदिक प्रयोग प्रदेशेषु संस्कृतानामेव अपां प्रोक्षणीय शब्देन उच्यमानत्वात् इति प्रथमः पूर्वपक्षः। द्वितीयः पूर्वपक्षः। प्रथम पूर्वपक्षे किम् अस्वारस्यं वर्तते इत्युक्ते प्रोक्षण्यादि शब्दानां वेदे एव प्रयोगः दृश्यते, लोके न दृश्यते इति मत्वा पूर्वपक्षः निरूपितः। तथा नास्ति, प्रोक्षण्यादि शब्दानां लोकेऽपि प्रयोगः दृश्यते इति निरूप्य, अतः प्रोक्षणीय शब्दार्थः उदकत्व जातिः इति निरूप्यते। पश्यन्तु, लोके जलक्रीडायां प्रोक्षणीभिः उद्वेजिता स्मः इति असंस्कृतासु अपि अप्सु यत्र जलक्रीडा होलाकादि उत्सवेषु क्रियते तत्र एतादृश व्यवहारः दृश्यते। तत्र तु अपां संस्कारः नास्ति, न क्रियते, तर्हि असंस्कृतासु अप्सु तद्विषये इत्यर्थः। प्रयोगः दृश्यते। तस्मात् यस्मात् लोकेऽपि एतादृश असंस्कृतासु अप्सु प्रोक्षण्यादि शब्दानाम् उपयोगः दृश्यते, तस्मात् अत्र पूर्ववत् बर्हिरादि शब्दे बर्हिष्त्वम् इत्यादि धर्मः एव शब्दार्थः इति यथा निरूपितं तद्वत् अत्रापि उदकत्व जातिः एव अर्थः इति निरूप्यते। लोके जलक्रीडायां प्रोक्षणीभिः उद्वेजिता स्मः इति असंस्कृतासु अप्सु प्रयोगात् एवं लोकेऽपि प्रयोगः दृश्यते इति कारणात् बर्हिरादि शब्दवत् जातौ रूढत्वात् उदकत्व जातिः प्रवृत्ति निमित्तम् इति एतावता द्वितीयः पूर्वपक्षः उक्तः। अधुना सिद्धान्ते या युक्तिः निरूप्यते तदनूद्य खण्ड्यते। सिद्धान्तिना एवमुच्यते, अर्थात् प्रोक्षणीः इत्यत्र काचन व्युत्पत्तिः प्रदर्श्यते शास्त्रानुसारेण। प्रकर्षेण उक्ष्यते आभिः इति व्युत्पत्त्या प्रोक्षण साधनं यद्भवति तद्वाचित्वम् अस्य शब्दस्य प्रोक्षणी शब्दस्य न तु जलमात्रवाचित्वम् उदकत्व जातिवाचित्वं नास्ति इति सिद्धान्तिना कथ्यते अग्रे। तन्मनसि निधाय पूर्वपक्षी खण्डयति, न च प्रकर्षेण उक्ष्यते आभिः इति योगः अत्र न इति आदौ एव वर्तते, न च शङ्कनीयः। पश्यन्तु, द्वितीय पूर्वपक्षिणा प्रोक्षणीय शब्दस्य यादृशः अर्थः उक्तः सः रूढ्यर्थः। सिद्धान्तिना अग्रे वक्ष्यमानः अर्थस्तु यौगिकार्थः। यौगिकार्थो नाम अवयवार्थ अवगमन पुरस्सरं पदार्थ निर्णयः यत्र क्रियते सः, अर्थात् प्रकृति प्रत्यय निरूपण पूर्वकम् अर्थावगतिः यत्र भवति तत्र यौगिकार्थः इत्युच्यते। तद् अनपेक्ष्य सम्भूय शब्दार्थः कश्चन साक्षात् भासते चेत् सः रूढ्यर्थः इति व्यवहारः शास्त्रे वर्तते। यदि सिद्धान्तानुसारेण वक्ष्यमानः अर्थः स्वीक्रियते सः यौगिकार्थः भवेत्।
अत्र तु द्वितीयपूर्वपक्षेण यः अर्थः उक्तः सः रूढ्यर्थः। अनयोर्मध्ये रूढ्यर्थः एव स्वीकर्तव्यः। कुतः? यौगिकार्थापेक्षया रूढ्यर्थस्यैव शीघ्रं प्रवृत्तिर्भवति। अवयवार्थनिरपेक्षेण सह प्रवर्तते खलु सः शब्दार्थः। अतः स एव झटिति उपस्थितः भवति। अतः यौगिकापेक्षया रूढेः प्राबल्यादेव सिद्धान्तिना यः अर्थः अग्रे वक्ष्यते सः न स्वीकर्तव्यः इति पूर्वमेव खण्डयति। न च प्रकर्षेण उक्ष्यते आभिः इति योगः अत्र शङ्कनीयः रूढेः प्रबलत्वात् इति पक्षान्तरं द्वितीयः पूर्वपक्षः इत्यर्थः। तत्र न तावत् संस्कारः युक्तः। प्रथमः यः पूर्वपक्षः उक्तः विशेषणे शक्तिः इति न्यायमादाय संस्कृतिः संस्कारः शब्दार्थः इति सः नैव स्वीकर्तव्यः, न युक्तः। कुतः? अन्योन्याश्रयदोषः भवति। कथम् अन्योन्याश्रयदोषः इत्युक्ते पश्यन्तु, अत्र प्रोक्षणीः आसादय इति वर्तते। तत्र आसादनं विधीयते प्रोक्षणी उद्दिश्य। तर्हि तत्र उद्देश्यं किम् इति निरूपणीयं। तदर्थं प्रोक्षणी शब्दार्थः कः इति आदौ निरूपणीयं वर्तते। प्रोक्षणी शब्दः कः इति प्रप्रथम विचारे एतादृश अभिमन्त्रण आसादनादि विशिष्टः पदार्थः इति अर्थनिर्णयः नैव कर्तुं शक्यः। कुतः? आसादनादि संस्कारानन्तरं तस्य प्रोक्षणी इति व्यवहारः भवति तस्य उदकस्य। तर्हि आसादनाद्यनन्तरमेव प्रोक्षणी शब्देन व्यवहारः कर्तुं शक्यते इति स्थितिः वर्तते। ततः प्राक् इत्युक्ते संस्कार वैशिष्ट्य संपादनात् प्राक् यदा आसादनं विधीयते तदानीं तु संस्कार वैशिष्ट्यं नास्ति तत्र जले वा अन्यस्मिन् पदार्थे। ततः प्राग् अस्माभिः प्रोक्षणी शब्दार्थः कः इति पृष्टे एवं वक्तुं न शक्यते आसादनादि संस्कार विशिष्टः पदार्थः इति वक्तुं न शक्यते। इतः परमेव तत् निरूपणीयं वर्तते। ततः प्रागेव प्रोक्षणी आसादय इति वाक्यार्थोऽपि वक्तव्यः। तर्हि प्रोक्षणी शब्दार्थः कः इति निरूपणार्थम् आसादनादि संस्कारः निरूपणीयः। आसादनादि संस्कार विधानार्थम् अर्थात् प्रोक्षणीः आसादय इति वाक्ये आसादनं विधीयते खलु, तस्य विधानार्थं प्रोक्षणी शब्दार्थः निरूपणीयः। तर्हि आदौ कस्य निरूपणं कर्तुं शक्यते? परस्परम् अन्यस्य अपेक्षा वर्तते। अयमेव अन्योन्याश्रयदोषः इति उच्यते। तथा च अयं पक्षः अर्थात् प्रोक्षण्यादि शब्दानां संस्कारः अर्थः इति यः पक्षः उक्तः सः कथञ्चिदपि न निरूपयितुं शक्यः। तदेव अत्र मनसि निधाय उच्यते अन्योन्याश्रयत्वात्। तत् कथम् अन्योन्याश्रयत्वम् इति निरूप्यते? विहितेषु अभिमन्त्रणादिषु संस्कारेषु अनुष्ठितेषु पश्चात् संस्कृतासु अप्सु प्रोक्षणी शब्द प्रवृत्तिर्भवति। ततः प्राक् एतादृश संस्कार वैशिष्ट्य संपादनात् प्राक् प्रोक्षणीः आसादय प्रोक्षणीम् अभिमन्त्रयत् इत्यादि वाक्यानि भवन्ति किल, आसादन अभिमन्त्रणादि संस्कार विधायक वाक्यानि। तत्र अर्थ बोधनार्थं प्रोक्षणी शब्दार्थः अपेक्षितः। तद्वदति तत्प्रवृत्तौ सत्याम् इत्युक्ते एतादृश संस्कार वैशिष्ट्ये संपादिते तदनन्तरमेव प्रोक्षणी आसादय इत्यादि वाक्यार्थावगतिर्भवति, अन्यथा न भवति। तत्प्रवृत्तौ सत्यां प्रोक्षणी शब्देन अपह अनूद्य अभिमन्त्रणादि सिद्धि अर्थात अभिमन्त्रणादि विधानं संभवति, अन्यथा न संभवति। तर्हि परस्परम् उभयोः अपेक्षा वर्तते इति कृत्वा अन्योन्याश्रय दोषः। अर्थात अस्य निरूपणात् प्राक् अर्थात प्रोक्षणीय शब्दार्थ निरूपणात् प्राक् अभिमन्त्रणादीनां विधानं न संभवति।
अभिमन्त्रणादीनां विधानं यावत् न सम्भवति तावत् प्रोक्षणीय शब्दस्य निरूपणं कर्तुं न शक्यते। शब्दार्थः कः इति ज्ञातुं न शक्यते इति अन्योन्याश्रयदोषः भवति। अतः प्रथमः पूर्वपक्षः कथञ्चिदपि युक्तः न भवति। तर्हि द्वितीयः पक्षः तत् स्वीकुर्मः चेत् तदपि न सम्भवति। नापि जातिपक्षः युक्तः। उदकत्वजातिः प्रोक्षणीय शब्दार्थः इत्युक्तं तन्न सम्भवति। उदकजातौ प्रोक्षणीय शब्दस्य वृद्धव्यवहारे पूर्वक्लुप्तत्वेन इतः परं शक्तेः कल्पनीयत्वात्। पश्यन्तु, उदकजातौ प्रोक्षणीय शब्दस्य वृद्धव्यवहारे पूर्वम् अक्लुप्तत्वेन, अर्थात प्रोक्षणीय शब्दस्य उदकार्थे प्रयोगः लोके न दृश्यते। क्वचित् तादृशं स्थलं प्रदर्शितं, तत् कदाचित् भ्रमेण स्यात् अथवा वैदिक प्रयोगे असकृत् दृष्टम् इति कृत्वा अत्र व्यवहारः केनचित् कृतं स्यात्। तावता सर्वत्र उदके वक्तव्ये प्रोक्षणीय शब्दः प्रयुज्यते इति तु नास्ति। अतः प्रोक्षणीय शब्दस्य उदकत्वम् अर्थः इति वृद्धव्यवहारः नास्ति इति वदति। उदकजातौ प्रोक्षणीय शब्दस्य वृद्धव्यवहारे पूर्वम् अक्लुप्तत्वेन इतः परं शक्तेः कल्पनीयत्वात्। इतः परम् इत्युक्ते अधुना विचारं कृत्वा प्रोक्षणीय शब्दस्य उदकत्वम् अर्थः इति कल्पनीय, शक्तिः कल्पनीया भवति इतः परमेव। इदं किमर्थमुच्यते? रूढिः प्रबला उत यौगिकार्थः वा इति पृष्टे रूढ्यर्थः एव प्रबलः, तत्र संशयो नास्ति। परन्तु अधुना विचारः सिद्धान्तिना कस्मिन् विषये क्रियते इत्युक्ते शब्दार्थः क्लुप्तः न वा इत्यत्र क्रियते। उदकत्वजातिः यः अर्थः उक्तः तत्र अस्य शब्दस्य शक्तिः न क्लुप्ता एतावता, परन्तु यौगिकवृत्तिस्तु क्लुप्ता वर्तते। कथम् इत्युक्ते शास्त्रमर्यादया सा वृत्तिः, यौगिकी वृत्तिः क्लुप्ता वर्तते। कथम् इति अग्रे ग्रन्थकारैः एव निरूप्यते। अत्र मध्ये कश्चन विषयः उच्यते। अत्र शक्तिः कल्पनीया यस्मात् तस्मात् उदकत्वं न रूढ्यर्थः, अन्यत्र क्वचित् रूढ्यर्थः क्लुप्तः तत् तथैव स्वीक्रियते। कुत्र इत्युक्ते गोशब्दवत् अश्वकर्णशब्दवत्। अत्र गौः इति शब्दः वर्तते, गच्छति इति गौः इति व्युत्पत्तिः वर्तते। यौगिकव्युत्पत्त्या अस्य शब्दस्य अर्थः कः इत्युक्ते यो यः गच्छति सः भवति, अर्थात् मनुष्यः अपि गौः भवितुमर्हति, न केवलं पशुः। परन्तु अस्माभिः तादृशः यौगिकार्थः न गृह्यते। ततः प्रागेव कस्मिंश्चित् अर्थे प्रसिद्धिः अस्ति। पशौ गोशब्दस्य प्रयोगः प्रसिद्धः वर्तते वृद्धव्यवहारे। तस्मात् गोशब्दार्थः मनुष्यः इति न कुत्रापि स्वीक्रियते, किन्तु पशुः इत्येव स्वीक्रियते। तर्हि एतादृशस्थले यौगिकार्थापेक्षया रूढ्यर्थस्यैव प्राबल्यम् इति न्यायमनुसृत्य अर्थनिर्णयः क्रियते। एवमेव अश्वकर्णः इति कश्चन शब्दः। अत्र अश्वस्य कर्णः, अश्वकर्णः इति न यौगिकार्थः स्वीकृतः, किन्तु अश्वकर्णः इति वृक्षविशेषस्य नाम वर्तते, संज्ञा। अत्र तु रूढ्यर्थः एव गृहीतः। तद्वत् प्रकृतस्थले वक्तुं न शक्यते। प्रोक्षणीय शब्दस्य उदकत्वम् अर्थः इति वक्तुं न शक्यते। कुतः तथा न शक्यते? प्रसिद्धिर्नास्ति, शक्तिः कल्पनीया इति वैलक्षण्यं प्रदर्शितम्। तर्हि कः वा अर्थः अत्र ग्रहीतव्यः वर्तते इति चेदुच्यते योगस्तु व्याकरणेन क्लुप्तः प्रकृतस्थले। पश्यन्तु, सम्यक् अयं विषयः ज्ञातव्यः। अत्र यौगिकरूढ्योः मध्ये कः प्रबलः इति विचारः पूर्वपक्षिणा निरूपितः, परन्तु तथा न विचारः क्रियते सिद्धान्तिना।
कल्प्ययोः मध्ये कस्य प्राबल्यम् इति निरूप्यते। अधुना यौगिकवृत्तेः क्लृप्तत्वं वर्तते। रूढेस्तु रूढिस् रूढ यः रूढः शब्दः वर्तते, रूढिः अर्थः इत्युच्यते। तस्याः रूढेः तु क्लृप्तत्वं नास्ति, कल्प्यत्वमेव वर्तते। अतः क्लृप्तकल्प्ययोर्मध्ये क्लृप्तस्यैव प्राबल्यम् इति न्यायमनुसृत्य सिद्धान्तः अत्र प्रवर्तते। अत एव सिद्धान्ती एवं कथयति, योगस्तु व्याकरणेन क्लृप्तः इति। उपसर्गात् उक्ष सेचने इत्यस्मात् धातोः करणे ल्युट् प्रत्ययेन व्युत्पादनात् प्रोक्षणम् इति शब्दः व्युत्पन्नः भवति। अत्र प्रोक्षणीः इति आपः उच्यते यस्मात्, तस्मात् स्त्रीत्व विवक्षायां प्रोक्षणीः इति शब्दः वर्तते। तावता सर्वत्र प्रोक्षणीः इत्येव भवति इति न। कदाचित् प्रोक्षण साधनम् अन्यद् वस्तु अस्ति चेत् तदनुगुणम् अत्र लिंग व्यत्यासः भवति। अत एव पश्यन्तु, अत्र सिद्धान्त एवं कश्चन विचारः कृतः किल, अस्य प्रयोजनं वर्तते। किं प्रयोजनम् इत्युक्ते, सोमारौद्रश्चरुः इति कश्चन यागः विहितः वर्तते, काम्येष्टि विहितः वर्तते, काचन इष्टिः। तत्र प्रोक्षण साधनं किं भवति? प्रकृतस्थले प्रोक्षण साधनम् उदकं वर्तते इति कृत्वा प्रोक्षणी इति शब्देन उदकमेव उच्यते अन्ततो गत्वा। परन्तु सर्वत्र प्रोक्षणी शब्देन उदकमेव उच्यते इति नास्ति। यत्र यद्विहितं तत्र तदेव प्रोक्षण साधनं भवति। तर्हि प्रोक्षणी शब्दः प्रोक्षण साधनं यद् वर्तते तदेव बोधयति। तत्र जलमस्ति चेत् प्रोक्षणीः इति स्त्रीत्वविवक्षा वर्तते, आपः इत्यतः प्रोक्षणीः इति व्यवहारः। यत्र घृतं भवति तत्र तु प्रोक्षणम् इति तत्र ऊहः क्रियते मन्त्रे। इदमेव प्रयोजनम् अस्य विचारस्य। पश्यन्तु, यदि द्वितीयपूर्वपक्षानुसारेण आपः एव उदकत्व जातिः अर्थः, तर्हि यत्र विकृतौ सोमा रौद्रश्चरुः इति वाक्यविहित विकृतौ उदकमेव किल प्रोक्षण साधनम्, अर्थात् प्रोक्षणम् आज्येन कर्तव्यम् इति विहितं तत्र। तर्हि तत्र उदकत्व जातिरेव नास्ति इति कृत्वा तत्र मन्त्रस्य प्रयोगः एव न भवति। कुतः? उदकत्व जाति नास्ति तत्र। तस्मात् तत्र किं न भवति, उदकत्व जातिर्नास्ति इति कृत्वा मन्त्रः एव लुप्यते द्वितीय पूर्वपक्षानुसारेण। प्रथम पक्षानुसारेण किं भवति, संस्कारः एव अर्थः इति कृत्वा तत्र उदकत्व जातिः अस्ति न वा, प्रोक्षणं तु वर्तते इति कृत्वा संस्कारः वर्तते इति कृत्वा प्रोक्षणीरासादय इति यथा मन्त्रः पठितः प्रकृतौ तथैव तत्रापि विकृतौ मन्त्रः पठनीयः भवेत्। परन्तु सिद्धान्तानुसारेण तथा नास्ति। प्रोक्षणम् इति नपुंसक लिंगं तत्र वक्तव्यं भवति। कुतः? घृतं तत्र प्रोक्षण साधनं वर्तते, अतः घृतशब्दस्य नपुंसकत्वादेव तत्र प्रोक्षणम् इति शब्दः निक्षेप्तव्यः भवति इति अस्य विचारस्य प्रयोजनं वर्तते। तथा च प्रोक्षण साधनं यदस्ति तदेव बोधयति यौगिकवृत्त्या अयं शब्दः इति निर्णयः कृतः। तथा च पूर्वस्मिन् अधिकरणे जातिः अर्थः इति यः निर्णयः कृतः सः अत्र खण्डितः। तादृश सः विषयः इति तस्मिन् वाक्ये इति न, तादृश सिद्धान्तः अत्र नास्ति। अस्मिन् शब्दे प्रोक्षण्यादि शब्दे तु जातिः न अर्थः, किन्तु एतादृशस्थले यौगिकार्थः एव स्वीकर्तव्यः। तर्हि कश्चन नियमः उक्तः किल अस्मिन् शास्त्रे, जातौ शक्तिः इति। तस्य नियमस्य का गतिः इति चेत् सः नियमः यौगिकार्थेषु न प्रवर्तते।
तर्हि मीमांसान्यायः एवं प्रसिद्धः वर्तते। जातो शक्तिवादः इति यः प्रसिद्धः वादः सः रूढ्यर्थे एव गृह्यते, यौगिकार्थे न गृह्यते इति सम्यक् बुद्धौ स्थापनीयं वर्तते। तादृश अर्थनिर्णयः अनेन अधिकरणेनैव भवति। अयं तु प्रोक्षणीयशब्दः यौगिकः वर्तते इत्यतः एतादृशस्थले प्रोक्षण्यादि अर्थः जातिः न भवति इति सम्यक् अवगन्तव्यं वर्तते। किञ्च अत्र द्रव्यम् अर्थः तदपि ज्ञातव्यं। यौगिकस्थले अर्थः विशेषणं न अर्थः, किन्तु तद्विशिष्ट द्रव्यमेव अर्थः उच्यते। प्रोक्षण साधनं यद् द्रव्यं तदेव शब्दार्थः भवति। तर्हि जातो शक्तिवादः अपि एतादृशस्थले नास्ति। विशेषणे शक्तिः यदुक्तं सोऽपि नियमः अत्र नास्ति, द्रव्यमेव बोधयति। अतः सम्यक् विवेकः कर्तव्यः। मीमांसाशास्त्रे एवं कश्चन वादः अस्ति, जातो शक्तिः इत्यङ्गीक्रियते अथवा विशेषणे शक्तिः इति, तत् कुत्र भवति कुत्र न भवति इत्यपि सम्यक् ज्ञातव्यम्। एवं रूपेण इदम् अधिकरणम् अत्र रचितं वर्तते। श्लोकार्थः उच्यते अधुना। प्रोक्षणीः संस्कृतिर्जातियोगो वा इति संशयः प्रदर्श्यते। प्रोक्षणीः इति शब्दः संस्कृतिं बोधयति, अर्थात् संस्कारं बोधयति, अथवा जातिं बोधयति, अथवा योगः अयं शब्दः यौगिकः शब्दः वा इति संशयः वर्तते। तत्र प्रथमः पूर्वपक्षः सर्वभूमिषु तथोक्तेः संस्कृतिः। सर्वभूमिषु इत्युक्ते वैदिकप्रयोगेषु सर्वत्र प्रोक्षणीयशब्दस्य प्रयोगः संस्कार विशिष्ट पदार्थे एव क्रियते, तस्मात् संस्कारः एव शब्दार्थः इति प्रथमः पूर्वपक्षः। सर्वभूमिषु तथोक्ते संस्कृतिः। अनन्तरं द्वितीयः पूर्वपक्षः जातिः स्याद् रूढेः प्रबलत्वतः। उदकत्वजातिः अर्थः कुतः? रूढ्या स एव अर्थः लोके प्रसिद्धः इति कृत्वा यौगिकापेक्षया रूढेः प्राबल्यात् प्रबलत्वतः स एव शब्दार्थः इति। इतः परं सिद्धान्तः तत्र प्रथमपूर्वपक्षखण्डनम् आदौ क्रियते। अन्योन्याश्रयतो नाद्यः इति, न जातिः कल्प्य शक्तितः इति द्वितीयपूर्वपक्षस्य खण्डनं। सिद्धान्तः उच्यते योगस्यात् क्लृप्तशक्तित्वात्। क्लृप्तशक्तित्वात् अत्र योगः स्वीकृतः। कथं कुत्र एषा व्युत्पत्तिः क्लृप्ता इत्युक्ते तदुच्यते क्लृप्तिर्व्याकरणात् भवेत् इति। एवम् इदम् अधिकरणं निरूपितम्। अग्रिमम् अधिकरणं निर्मन्थ्याधिकरणम्। अत्र पूर्वाधिकरणे यः पूर्वपक्षः उक्तः स एव अत्र वर्तते इति कृत्वा दृष्टान्तसङ्गतिः एवम् आतिदेशिकसङ्गतिः इत्यपि वक्तुं शक्यते। उभयोः अर्थः समानः। पूर्वं यादृशयुक्त्या विषयः निरूपितः सा एव युक्तिः अत्रापि आद्रियते इति कृत्वा दृष्टान्तसङ्गतिः आतिदेशिक तदधिदिश्यते तथैव स्वीक्रियते इति कृत्वा आतिदेशिकी सङ्गतिः इत्यपि वक्तुं शक्यते। दशमाधिकरणम् आरचयति। रूढिर्योगो योगरूढिर्वा निर्मन्थ्यस्य वर्तनम् आद्यौ पूर्ववदन्त्यः पूर्ववत् अन्त्यः चिर अचिरजातेर्नावनीतवत्। अग्निचयने श्रूयते निर्मन्थ्येन इष्टकाः पचन्ति इति। तत्र निर्मन्थ्य शब्दस्य स्वार्थे कीदृशी वृत्तिः इति संशये बर्हिरादि शब्दवत् लौकिक वैदिक साधारण्यात् वह्नि जातौ रूढिः इत्येकः पक्षः। अर्थात् पूर्वस्मिन् अधिकरणे यः द्वितीयः पूर्वपक्षः सः अत्र प्रथमः पूर्वपक्षः वर्तते। किं वदति इत्युक्ते निर्मन्थ्य शब्दार्थः कः, तत्र का वृत्तिः आद्रियते इति प्रश्नः वर्तते, संशयः अयं वर्तते। तदानीं प्रथमः पूर्वपक्षः किं वदति इत्युक्ते निर्मन्थ्य शब्दस्य
स्वार्थे कीदृशी वृत्तिः इति संशये बर्हिरादिशब्दवत् लौकिक वैदिक साधारण्यात् वह्निजातो रूढिः। अयं शब्दः निर्मन्थ्य शब्दः लोकेऽपि वह्निं बोधयति। वैदिक प्रयोगेषु अपि निर्मन्थ्य शब्देन वह्निः एव उच्यते। तर्हि जातौ शक्तिवादम् अङ्गीकृत्य अत्र निर्मन्थ्य शब्दस्य रूढ्या वह्नित्व जातिः अर्थः इति प्रथमः पूर्वपक्षः। द्वितीयः पूर्वपक्षः उच्यते परोक्षणी शब्दवत् रूढेः अक्लृप्तत्वात् अरणि निर्मथन जन्यत्वाच्च योगः इति पक्षान्तरम्। पूर्वस्मिन् अधिकरणे या सिद्धांत युक्तिः आसीत् सा अत्र द्वितीय पूर्वपक्ष युक्तिः भवति। कथमिति पश्यन्तु। परोक्षणी शब्दस्य प्रसिद्धिर्वृद्धव्यवहारात् जातौ व्यवहारः नास्ति, शब्द प्रयोगः नास्ति इति उक्तम्। तदेव अत्र वदति परोक्षणी शब्दवत् रूढेः अक्लुप्तत्वात्। तर्हि किं कर्तव्यमस्ति? यौगिकवृत्त्या अर्थः निर्णेयः। किमिति अर्थः निर्णेयः इत्युक्ते अरणि निर्मथनजन्यत्वात्। मथनेन अरणौ मथनं कृत्वा यः अग्निः सम्पादितः भवति स एव निर्मन्थ्य शब्दार्थः इति यौगिकवृत्तिः आद्रियते। निर्मन्थनजन्यत्वाच्च योगः इति पक्षान्तरं द्वितीयः पूर्वपक्षः। इतः परं सिद्धान्तः अत्र नूतनः कश्चन विषयः उच्यते। लौकिक निर्मन्थनेन चिरनिर्मन्थनेन च जन्यं वारयितुं योगरूढिः पंकजादिवत् आश्रयणीया। अत्र कश्चन विषयः ज्ञातव्यः। निर्मन्थनेन यः अग्निः जायते स एव अत्र विधीयते इति उच्यते। अत्र वाक्यार्थः कः अस्ति? निर्मन्थ्येन इष्टकाः पचन्ति इत्यत्र निर्मन्थ्येन इत्यत्र तृतीया वर्तते। तर्हि मथनजन्य अग्निः कारणम् इति ज्ञायते। किं प्रति इत्युक्ते इष्टका प्रति। इष्टकाः पक्तव्याः वर्तन्ते। केन इत्युक्ते वह्निना। तर्हि सः वह्निः कः, कीदृशः इत्युक्ते मथनजन्यः वह्निः इति अर्थः लभ्यते। तत्र कीदृशः वह्नि मथनजन्यः इत्युक्ते लौकिक निर्मन्थनेन जायमानः यः वह्निः तमादाय पाकः, इष्टकानां पाकः कर्तव्यः वा। यदा तादृश अर्थः गृह्यते तर्हि द्वितीय पूर्वपक्षः आदृतः स्यात्। अर्थात् लौकिक मथनजन्यः वह्निः अपेक्षितः। सः यः कोऽपि भवतु, लौकिक मथनजन्यः वा अथवा प्रयोग मध्ये तदानीं मंत्रपूर्वकं मथनं कृत्वा संपादितः वह्निर्वा भवतु, यः कोऽपि भवतु, मथनजन्य वह्निः अपेक्षितः इति भवेत्। द्वितीय पूर्वपक्ष आश्रये फलं भवति। प्रथम पूर्वपक्ष आश्रये तु तदपि न। वह्नित्व जाति विशिष्टः कश्चन पदार्थः, यः कोऽपि मथनजन्यः वा भवतु अमथनजन्यः वा, यः कोऽपि वह्निः वह्नित्व विशिष्टः कश्चन पदार्थः अपेक्षितः, वह्नित्वमेव अर्थः इति कृत्वा। तर्हि प्रथमपक्ष आश्रये पूर्वपक्षाश्रये वह्नित्व विशिष्टः कश्चन वह्निः अपेक्षितः पाकार्थम्, इष्टकानां पाकार्थं। द्वितीय पूर्वपक्ष आश्रये तु मथनजन्य वह्निः अपेक्षितः। सः वह्निः लौकिक मथनजन्यः वा अथवा प्रयोग मध्ये मंत्रपूर्वक मथनजन्य अग्निः वा, तथा भेदो नास्ति। यः कश्चन मथनजन्य वह्निः अपेक्षितः इति भवेत्। सिद्धान्ते तु तथा नास्ति। अत्र यौगिकवृत्तिः न अंगीकृता, किन्तु योगरूढिः इति काचन अन्या वृत्तिः उच्यते, सा अंगीकृता भवति। तेन किं भवति फलम् इत्युक्ते प्रयोग मध्ये मंत्रपूर्वकं मथनं कृत्वा तदादाय इष्टकानां पाकः कर्तव्यः भवति इति सिद्धान्तः कथ्यते। पश्यन्तु, अधुना योगरूढेः उपयोगः कः वर्तते इति स्पष्टं निरूप्यते। लौकिक निर्मन्थनेन चिरनिर्मन्थनेन च जन्यं वारयितुं योगरूढिः पंकजादिवत् आश्रयनीया। कः अभिप्रायः अस्याः पंक्तेः इत्युक्ते द्वितीय पूर्वपक्षे किम् उक्तं? मन्थनजन्य वह्निः अत्र साधनम् इति।
तथा न स्वीकर्तव्यम्। मन्त्रपूर्वकमथनं कृत्वा यः वह्निः जायते तेनैव पाकः कर्तव्यः। तर्हि कस्य वारणं जातम् इत्युक्ते केवलमथनजन्य लौकिकमथनजन्यवह्नेः वारणं जातं। तावता अपेक्षितः अर्थः लब्धः इति न। अत्र मथनजन्यः वह्निः अपि विविधः दृश्यते। अर्थात् अग्नेः आधानं क्रियते किल, तत्रापि मथनजन्यवह्निः एव भवति। गार्हपत्यसम्पादनं ततः आहवनीयस्य इति क्रमेण भवति। सोऽपि वह्निः मथनजन्यवह्निः एव, अर्थात् मन्त्रपूर्वक प्रयोगमध्ये कृत मथनजन्यवह्निः एव, परन्तु सः चिरनिर्मितवह्निः इत्युच्यते। तदेव अत्र चिरनिर्मन्थनेन जायमानः वह्निः इति शब्देन उक्तम्। तर्हि सोऽपि न स्वीकर्तव्यः। तस्मिन् काले चयनार्थम्, अग्निचयनार्थं, स्थण्डिल निर्माणार्थं मध्ये प्रयोग मध्ये मथनं कृत्वा वह्निः सम्पादनीयः। स एव निर्मन्थ्य शब्दस्य अर्थः, न तु लौकिक निर्मन्थनजन्य वह्निः न वा चिरनिर्मन्थनेन, अर्थात् आधानकाले मथित मथनजन्य वह्निः, सोऽपि न अर्थः, किन्तु प्रयोगमध्ये तस्मिन्नेव काले अचिरात् मंथनेन जायमानः वह्निः एव निर्मन्थ्य शब्दार्थः इति सिद्धान्तः। अधुना शब्दार्थः कः इति निरूपितं। तत्र योगरूढिः इत्युक्तं किल, तस्य अर्थः कः इति चेदुच्यते योगरूढेः प्रयोजनं किम् इत्युक्ते एकम् उदाहरणम् अत्रैव उक्तं, पङ्कजादिशब्दवत् इति। पश्यन्तु, पङ्कजशब्दः वर्तते। अत्र व्युत्पत्तिः का अस्ति, पंकात् जायते इति पंकजम् इति। तर्हि पंकजशब्देन यथा कमलम् उच्यते लोके, तद्वत् शैवालादिः, मीनादिः, भेकादिः सर्वमपि वक्तुं शक्यते। कुतः एते सर्वेपि पदार्थाः पंकादेव जायन्ते किल, तस्मात् पंकजम् इत्यनेन शैवालं वा मीनः वा यः कोऽपि पदार्थः, जलजः कश्चन पदार्थः वक्तुं शक्यः इति भवेत्। परन्तु तथा लोके व्यवहारो नास्ति। यद्यपि यौगिकवृत्त्या तादृश व्यवहारः कर्तुं शक्यते, अथापि यौगिकवृत्तिम् आदाय ततः परं कस्मिंश्चिदेव अर्थे, एकस्मिन्नेव अर्थे अयं शब्दः प्रयोक्तव्यः इति नियमः कल्प्यते। तादृश नियमः एव योगरूढिः इत्युच्यते। इत्युक्ते अवयवार्थमादाय क्वचित् शब्द व्यवहारः क्रियते, तादृश व्यवहारः सर्वत्र प्रसरति, प्रसारणं मास्तु अस्मिन्नेव अर्थे अयं शब्दः उपयोक्तव्यः इति नियमः क्रियते किल, स एव तादृश शब्दः एव योगरूढिः इत्युच्यते। अर्थात् पश्यन्तु, पङ्कजादि शब्दानां प्रवृत्तिनिमित्तं तु सर्वत्र अनुसृतं वर्तते। सर्वत्र इत्युक्ते कमले, शैवाले एतादृश पदार्थे अनुगतं वर्तते। अथापि शब्दव्यवहारः तत्र न कर्तव्यः इति लोकमर्यादा अस्ति। एतादृश शब्दानां योगरूढिः इति वृत्तिः वर्तते इति अङ्गीक्रियते शास्त्रे। प्रायशः अन्येषु दर्शनेषु एतादृश योगरूढिः इति काचन वृत्तिः न अङ्गीक्रियते। अत्रैव मीमांसाशास्त्रे अङ्गीक्रियते। तत्रापि प्राचीनमतानुसारेण, नवीनमतानुसारेण मीमांसकानामपि मते योगरूढिः न अङ्गीकृता। कुतः? प्राचीनप्रयोगाभावादेव तादृशस्थले इत्युक्ते मीनशैवालादौ पङ्कजादिशब्दानां प्रयोगः नास्ति, व्यवहारो नास्ति। तेनैव सः व्यवहारः वारितः। एवं सति किमर्थं योगरूढिः इति काचन अतिरिक्ता वृत्तिः अङ्गीकर्तव्या? गौरवं किल। तस्मात् नवीनमीमांसकैः प्राचीनप्रयोगवशेनैव एतादृश अनपेक्षितव्यवहारः वादितः भवति। तस्मात् योगरूढिः नापेक्षिता इति वदन्ति। अत्र तु स्थितस्य गतिः उच्यते। योगरूढिः प्राचीनैः अङ्गीकृता, तदस्मिन् अधिकरणे निरूपिता च इति कृत्वा अस्माभिः तस्य विवरणं क्रियते। लौकिकनिर्मन्थनेन, चिरनिर्मन्थनेन च जन्यं
वह्निं वारयितुमेव योगरूढिः पंकजादि शब्दवत् आश्रयनीया। तस्य विवरणं क्रियते। आधानकाले निर्मथ्य गार्हपत्ये नित्यं धृतः अग्निः चिरनिर्मथितः अग्निः इत्युच्यते इति एकः। वारणीयः इति यः उक्तः वह्निः सः। अनन्तरं चयनकाले निर्मथ्य उखासु धृतः अग्निः आचिरनिर्मथितः। अदमेव अग्निः अपेक्षितः। पश्यन्तु, चयनकाले प्रयोगमध्ये लौकिकः यः निर्मथितः अग्निः सोऽपि वारणीयः। अनन्तरम् आधानकाले इत्यारभ्य यः चिरनिर्मथितः अग्निः उक्तः सोऽपि वारणीयः। सोऽपि अत्र निर्मथ्य शब्दस्य अर्थः नास्ति। तर्हि कः इति चेत् चयनकाले निर्मथ्य मथनं कृत्वा उखासु धृतः अग्निः एव आचिरनिर्मथितः अग्निः, स एव अत्र निर्मथ्य शब्देन उच्यते। सद्य एव लौकिकमथनेन जातः अग्निः आचिरनिर्मथितः, तेन तेनैव इत्यर्थः। इष्टकाः पच्यन्ते। यथा पुराण नूतनयोः घृतयोः नवनीतजन्यत्वे समाने अपि योगरूढ्या नूतनमेव नावनीतम् इति व्यवह्रियते तद्वत्। एकः दृष्टान्तः अत्र पश्यन्तु। नवनीतजन्यत्वं पुराणघृते वा नूतनघृते वा अवश्यं वर्तते एव। घृतम् इत्युक्ते तद् नवनीतजन्यमेव भवति। परन्तु नावनीतम् इति शब्दप्रयोगः कीदृश अर्थे भवति इत्युक्ते नूतनघृते एव भवति। सद्यः मथनं कृत्वा नवनीतात् जायमानं घृतं यदस्ति तदेव घृतं नावनीतशब्देन व्यवह्रियते, बोध्यते। तत् कथं? प्रवृत्तिनिमित्तं तु उभयत्र समानं। पुराणघृते वा नूतनघृते वा उभयत्र समानं चेत् कथम् अत्रैव व्यवहारः इति चेत् तत्रापि योगरूढिः अङ्गीकृता इत्यर्थः। यथा हय्यङ्गवीनमादाय इत्यस्मिन् श्लोके रघुवंशे प्रथमसर्गे कश्चन श्लोकांशः वर्तते। तत्र राजानं द्रष्टुं सर्वेपि पुरजनाः आगत्य सद्यः निर्मितं घृतम् आदाय स्थितवन्तः इति तत्र तद्बोधयितुं हय्यङ्गवपद प्रयोगः तत्र कृतः। तद्वत् अत्रापि नावनीतपदं नूतननिर्मितघृते एव उपयुज्यते। यथा तद्वत् अत्रापि निर्मन्थ्यशब्दः अचिरमथनजन्य वह्निमेव बोधयति। यथा पुराण नूतनयोः घृतयोः नवनीतजन्यत्वे समाने अपि योगरूढ्या नूतनमेव नावनीतम् इति व्यवह्रियते तद्वत् इति अधिकरणार्थः निरूपितः। श्लोकः पठ्यते। रूढिर्योगो योगरूढिर्वा इति संशयः। रूढिः वा योगः वा योगरूढिर्वा इति। निर्मन्थ्यस्य वर्तनम् आद्यौ पूर्ववदन्त्यः। अत्र विशिष्य श्लोके पूर्वपक्षस्य उल्लेखनं न क्रियते। पूर्वस्मिन्नेव अधिकरणे कृतमिति कृत्वा अनुपदम् इदम् अधिकरणं प्रवृत्तम्, अतः उपस्थितमेव भवति सर्वम् इति कृत्वा आद्यौ पूर्ववत् इति पूर्ववत् शब्देन अत्र अस्मिन् अधिकरणे निरूपितौ पूर्वपक्षौ श्लोकेन संगृहीतौ पूर्ववत् इति। अन्त्यः अचिरजातेः नावनीतवत् अचिरजातेः एव किमिव नावनीतवत् इति अस्मिन् अधिकरणे योगरूढिः अङ्गीकृता क्वचित् इति निरूपितं वर्तते। एतावता इदम् अधिकरणं समाप्यते। अत्र समापयामः। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।